ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वश युधिष्ठिर शान्तनवं पुनरेवाभ्यभासत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपमुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयर्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवर्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतो भवद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाख्यं स्तवेरर्चेर्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो अव्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोको प्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियोज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता। अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दनसृष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः। शङ्खभृर्नन्दकी चक्रिति किलकं साङ्ग्रधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं। त्रिसामा सामग सामीति कवचम्। आनन्दं परब्रह्मेति योनिः। ऋतुसुदर्शनकाल इति दिग्बन्धः। श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यर्थं सहस्रनाम जपे विनियोगः। ध्यानम्। क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लप्तासनस्थः स्फटिकमणिनिभे मौक्तिर्कैमण्डिताङ्गा शुभ्रैरभैरदभ्रैरुपरि विरचिते मुक्तपीयूषवर्षे आनन्देनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः। भूपादो यस्य नाभिर्व्यदसुरनिलश्चन्द्रसूर्यो च नेत्रे कर्णावासः शिरोद्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः। अन्तस्तं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यै चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्भिध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। मेघश्यामपीतकौसेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताख्यं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताख्यमलं कृतं। चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागति अव्यय पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधान पुरुषेश्वर नारसिंह वपु श्रीमान् केशव पुरुषोत्तम। सर्व सर्व शिवस्थाणुर्भूतादिर्निर्धिरव्यय सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वर। स्वयंभु शम्भुरादित्य पुष्कराख्यो महास्वन अनादिनिधनो धाता विधाता धातुरुत्तम। अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभु विश्वकर्मा मनुस्त्वष्टास्तविष्ठस्तविरो ध्रुव। अग्राह्य शाश्वतः कृष्णो लोहिताख्य प्रतर्तनः प्रभुतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भ भूगर्भो माधवो मधुसूदन। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रम अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान्। सुरेश शरणं शर्म विश्वरेतः प्रजाभव अह संवत्सरो व्यालः प्रत्यय सर्वदर्शन। अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः। वृषकपीरमेयात्मा सर्वयोगविनिसृत। वसुर्वसुमना सत्य समात्मा सन्मित समा। अमोघ पुण्डरीकाख्यो वृषकर्मा वृषाकृति। रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिस्रवा। अमृत शाश्वतस्थाणुर्वरारोहो महातपा। सर्वग सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कवि। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्ष कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदातिजः। अनघो विजयो जेता विश्वयोनि पुनर्वसु। उपेन्द्रो वामनः प्रांशुर्मोघसूचिरुर्चितः। अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी विरहा माधवो मधु। अतीन्द्रियो महामायो महाच्छाहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमान् मेयात्मा महाद्रिधृक्। महेश्वासो महीभर्ता श्रीनिवास सतां गति। अनिरुद्ध सुरानन्दो गोविन्दो गोविदां पतिः। मरीचिर्दमनोहंस सुपर्णो भुजगोत्तम। हिरण्यनाभसुतपा पद्मनाभ प्रजापतिः। अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विस्तृतात्मा सुरारिहा। गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः। निमिषो निमिषस्रग्वी वाचस्पतिरुदारधी। अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्ध विश्वात्मा सहस्राख्य सहस्रपात्। आवर्तनो निवृतात्मा संवृत सम्प्रमर्दन। अह सर्वर्तको वह्नि रनिलो धरणीधरः। सुप्रसाद प्रसन्नात्मा विश्वधृग् विश्वभुग् विभु। सत्कर्ता सत्कृतः साधुर्जहु नारायणो नरः। असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचि। सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधन। वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूप सिपिविष्टः प्रकाशन। अजोस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः। रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशु भास्करद्युतिः। अमृतांशुद्भवो भानु ससबिन्दु सुरेश्वरः। औषधं जगतः सेतु सत्यधर्म पराक्रम। भूतभव्य भवर्नाथ पवन पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभु। योगादिकृदयोगावर्तो नैकमायो महासनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुसो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युत प्रथित प्राण प्राणदो वासवानुजः। अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः। स्कन्दः स्कन्दधरोद्धूर्यो वरदो वायुवाहन। वासुदेवो बृहद्भानु आदिदेव पुरन्दरः। अशोकोस्तारणस्तारसूरसौरीर्जनीश्वरः। अनुकूलसतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभोऽरविन्दाख्य पद्मगर्भशरीरभृत् महर्धिरुद्धवृद्धात्मा महाख्यो गरुडध्वजः। अतुलसरभो भीम समयज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विख्यरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमितासनः। उद्भव क्षोभणो देव श्रीगर्भ परमेश्वर करणं कारणं कर्ता विकर्ता गहनो गुह। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धि परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः। रामो विराम विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्म धर्मविदुत्तमः। वैकुण्ठपुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुसुदर्शनः कालः परमेष्ठी परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिण। विस्तारस्तावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः। अनिवीर्णस्तविष्ठो भू धर्मयूपो महामख नक्षत्रनेमि नक्षत्री क्षमस्ख्यामः समीहन। यज्ञ इत्यो महेज्यश्च क्रतुसत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रत सुमुख सूक्ष्मः सुघोष सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारण। स्वापन सुवसो व्यापी नैकात्मा नैककर्मकृत् वच्छरो वच्छलो वच्छी रत्नगर्भो धनीश्वर। धर्मगुप्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अभिज्ञाता सहस्रांश्रु विधाता कृतलक्षण। गभस्ति नेमि सत्त्वस्त सिंहो भूतमहेश्वर। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणं सोमपोऽमृतप सोम पुरुजित्पुरुषोत्तमः। विनयो जय सत्यं सन्धो दासार्ह सात्वतां पति जीवो विनयिता साखी मुकुन्दो मितविक्रम। अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार स्वाभाव्यो जितामित्रप्रमोदनः। आनन्दनन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपति। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराह गोविन्द सुषेण कनकाङ्गदी। गुह्यो गभीरगहनो गुप्तश्चक्रगदाधर वेधा स्वाङ्गोजितः कृष्णो दृढसङ्कर्षणोच्युतः। वरुणो वारुणो वृक्ष पुष्कराख्यो महामनः भगवान् भगहानन्दी वनमाली हलायुध। आदित्य ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः। दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिर्यो निजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषक्। संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम्। शुभाङ्गशान्तिदः स्रष्टा कुमुदः कुबलेशयः। गोहितो गोपतिर्गोप्ता वृषभाख्यो वृषप्रिय। अनिवर्ती निवृतात्मा संक्षेप्ता क्षेमकृच्छिव। श्रीवत्सवख्या श्रीवास श्रीपति श्रीमताम्बरः। श्रीद श्रीस श्रीनिवासः श्रीनिधि श्रीविभावनः। श्रीधर श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः। स्वख्यः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः। उदीर्णः सर्वतश्चक्षुरनीसः शाश्वतस्थिर। भूषयो भूषणो भूतिर्विशको शोकनाशनः। अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथ प्रद्युम्नोमितविक्रमः। कालनेमी निहावीरः शौरिः सूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामिकान्तः कृतागमः। अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतु महायज्वा महायज्ञो महाहविः। स्तभ्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः। पूर्णः पुरयिता पुण्यः पुण्यकीर्तिरनामयः। मनोजोऽवस्थितकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सद्गति सत्कृति सत्ता सद्भुति सत्परायणः। सुरसेनो यदुश्रेष्ठः सर्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासुनिलयो नलः। दर्पहा दर्पदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्ति दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः। एकोनैकसबकः किं यत्तत्पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सल। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी। विरहा विषमशून्यो घृताशिरश्चलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो ब्रूसो द्युतिधर सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मुतिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गलोकसारङ्ग सुतन्तुस्तन्तुवर्धन। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भव सुन्दर सुन्दो रत्ननाभ सुलोचनः। अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरोख्यभ्यः सर्ववागीश्वरेश्वरः। महाह्रदो महागर्तो महाभूतो महानिधि। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः। अमृतां सोऽमृतवपु सर्वज्ञ सर्वतोमुख। सुलभ सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधोदुम्बरस्वत्थश्चाणुरान्ध्रनिषूदनः। सहस्रार्ची सप्तजीवः सप्तेधा सप्तवाहन। अमृतिरत्नघोचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्कृशस्थूलो गुणभृर्निर्गुणो महान्। अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धन। भारभृत्कथितो योगी योगी स सर्वकामदः। आश्रमश्रमणख्यामः सुपर्णो वायुवाहन। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायण। अभिप्रायप्रियारोहो प्रियकृत्प्रीतिवर्धन। विहाय सगतिर्ज्योतिः सुरुचिहृतभृग्विभो। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिवीर्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्तिद स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणा। अरौद्रकुण्डली चक्री विक्रम्यूर्जितशासनः। शब्दातिगशब्दसः शिशिरः सर्वरीकरः। अक्रूरपेशलो दक्षो दक्षिणाक्षमिणाम्बरः। विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उतारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। विरहारक्षणौ सन्तः जीवनपर्यवस्थितः। अनन्तरूपो अनन्त श्रीर्जितमन्युभयापः। चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जनजन्मादि भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासप्रजागरः। ऊर्ध्वगसत्पथाचारः प्राणदप्रणवः पणः। प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः। भूर्भुवस्वस्तरुस्तार सविता प्रपितामह। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्ग्यो यज्ञवाहनः। यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुग्यज्ञसाधनः। यज्ञान्तकृत् यज्ञगुह्यम् अर्णमर्णाद एव च। आत्मयोनि स्वयं जातो वैखानः सामगायन। देवकीनन्दनः स्रष्टा क्षितिः पापनाशन। शङ्खभृर्नन्दकी चक्री साङ्ग्रधन्वा गदाधर। रथाङ्गपाणिरोक्षोभ्यो सर्वप्रहरणायुध। सर्वप्रहरणायुध ॐ नम इति। वनमाली गदी साङ्ग्री शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदी साङ्ग्री शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदी साङ्ग्री शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णु वासुदेवोऽभिरक्षतु। भीष्म उवाच। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं। य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत्। नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्याच्छ्रुतसुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी च अर्थमाप्नुयात्। कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां। भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः। सहस्रं वासुदेवस्य नाम्नामेत प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च। अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। भवत्यरोगद्योतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येतापर्णापदः। दुर्गान्यतितरत्यासुः पुरुष पुरुषोत्तमम्। स्तुवर्नामसहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेवभक्तानामशुभं विद्यते क्वचित्। जन्ममृत्यो जराव्याधि भयं नैव उपजायते। इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः। युज्येतात्मसुखख्यान्ति श्रीधृति स्मृतिकीर्तिभिः। न क्रोधो न च माच्छर्यं न लोभो न शुभामतिः। भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौ सचन्द्रार्कनक्षत्रा खं दिशो भूर्महोदधि। वासुदेवस्य वीर्येण विधृतानि महात्मनः। ससुरासुरगन्धर्वं सयक्षरोगराक्षसम्। जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः। वासुदेवात्मकान्याहो क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानमाचार प्रथमं परिकल्पते। आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषय पितरो देवा महाभूतानि धातवः। जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम्। योगज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च। वेदा शास्त्राणि विज्ञानमेतच्छर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकसः। त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं। पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं। भजन्ति ये पुष्कराख्यं न ते यान्ति पराभवं, न ते यान्ति पराभवम्। ॐ नमः इति। अर्जुन उवाच। पद्मपत्र विशालाख्य पद्मनाभ सुरोत्तम। भक्तानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच। यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव। सोऽहमेकेन श्लोकेन स्तुत एव न संशयः, स्तुत एव न संशय। ॐ नमः इति। व्यास उवाच। वासनाद् वासुदेवस्य वासितं भुवनत्रयं। सर्वभूतानि वासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमस्तुते। ॐ नमः इति। पार्वत्युवाच। केनोपायेन लघुना विष्णुर्नाम सहस्रकं। पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वरोवाच। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन। ॐ नमः इति। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाखिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे ॐ नम इति। सञ्जय उवाच। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीर्विजयो भूति ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच। अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विसन्ना शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमाना। सङ्कीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। इति श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रं सम्पूर्णम्।